अष्टभुजां त्रिनयनां ज्वालामाला विभूषितं मादलं त्रिशूलं चक्रं पाशं धनुर्बाणं तथा कमलां अभयहस्तां महामहिषवाहिनीं सिंहनगद्दे श्रीदेवीं नमस्ते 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 ज्वालामालिनी। ॐ आं क्रों ह्रीं मंत्रपूर्णां मंत्रप्रभां मंत्रावृतां मंत्रस्थितां मंत्रप्रियां मंत्राक्षरीं ॐ आं क्रों ह्रीं मंत्रशिल्पां मंत्रमुग्धां मंत्रात्मिकां ॐ आं क्रों ह्रीं महामंत्रं नमस्ते ज्वालामालिनीं। ॐ आं क्रों ह्रीं मंत्रोज्ज्वलां ज्वालयक्षीं ज्वलेश्वरीं ज्वालिनीं ज्वालजैनाम्बां उज्ज्वलं प्रज्वलं ज्वलां ज्वालमण्डलमध्यस्थां ज्वालतेजोविराजितां ज्वालव्योहां ज्वालांगनां नमस्ते ज्वालामालिनीं। गेरुसप्पे पूर्वावासां गेरुसप्पे त्यजाम्बिकां समन्तभद्रस्वप्नां समन्तमार्गदर्शिनी समन्तार्य प्रतिष्ठां वां सिंहनगद्दे श्रीमयीं लक्ष्मीसेन करार्चां वां नमस्ते ज्वालामालिनी। लक्ष्मीसेन भूमिकाम्बां लक्ष्मीसेन यशोधरीं लक्ष्मीसेन प्रसन्नाम्बां लक्ष्मीसेन स्वयं प्रभां लक्ष्मीसेन कीर्ति दिव्यां लक्ष्मीसेनार्यशाश्वतीं लक्ष्मीसेनार्य श्रीदीप्ता नमस्ते ज्वालामालिनीं। चंद्रप्रभ सेवासक्तां चंद्रप्रभ पद प्रभां
चंद्रप्रभपदाम्भोजां चंद्रप्रभानुकूलिनीं चंद्रप्रभसभामध्ये दत्तगणधरसंस्तुतां चंद्रप्रभकृपापात्रां नमस्ते ज्वालामालिनी। सिंहनगद्यश्रीपुण्यां सिंहनगद्यपावनीं सिंहनगद्यजैनश्रीं मूडबिदिरे श्रीमयीं निट्टूरुपुरवर्धाम्बां निट्टूरुजनमोदिनी नेपालाढ्य ज्वालामुखी नमस्ते ज्वालामालिनी। जैनश्रीधर्म मार्गस्थां दशधर्मविलासिनी त्रिमूलार्थ सुहासाम्बां द्वादशानुप्रेक्षा प्रियां जैनश्रीदिव्यज्ञानाम्बां श्रुतस्कन्दतरङ्गिणीं पञ्चपापनिवाराम्बां नमस्ते नमस्ते ज्वालामालिनी। रत्नत्रयगुणसंस्थां सप्तव्यसननाशिनीं श्रावणीजन श्रीदेवीं सप्ततत्त्वान्तरस्थितां श्रावक षट्कर्म सुप्रीतां श्रावकी मण्डलावृतां जैननोम्पी व्रतमालां नमस्ते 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 ज्वालामालिनी। यक्षिणीं यक्षदिव्याम्बां यक्षाढ्यां यक्षमालिनीं यक्षेश्वरीं चक्रेश्वरीं रोहिणीं प्रज्ञप्तिं तथा वज्रशृङ्खलां वज्राङ्कुशां मनोवेगीं च कालिकां यक्षश्री यक्षिकां यक्षीं नमस्ते ज्वालामालिनी। श्रीयक्षीं ज्वालामालाम्बां महाकाली च मानवीं गौरीं गान्धारीं वैरूढीं अनन्तमतीं मानसीं महामानसीं दयां विजयाम् अपराजिताम् बहुरूपिणीं चामुण्डीं नमस्ते नमस्ते।
मालिनी। कूष्मांडिनीं पद्मावतीं सिद्धायिनीं अर्हान्वयां ब्राह्मीं महेशीं कौमारीं वैष्णवीं वाराहीं तथा इन्द्राणीं चैव चामुण्डीं महालक्ष्मी स्वरूपिणी अष्टमातृकारूपश्री नमस्ते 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 ज्वालामालिनी स्कंदमातां कालरात्रिं महागौरीं कात्यायिनीं सिद्धिदात्रीं नवदुर्गां दुर्गां दुर्गतिनाशिनीं दुर्लभां दुर्गमां दक्षां नमस्ते नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं मंत्रयुक्तां संसारकष्टनाशिनीं ॐ आं क्रों ह्रीं मंत्रस्थिता भवसागरतारिणी ॐ आं क्रों ह्रीं मंत्रचित्ता जिनभक्तिप्रसादिनी शतोत्तर दिव्यनामाढ्यां नमस्ते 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 ज्वालामालिनी ॐ आं क्रों ह्रीं रत्नप्रभां रत्नोज्ज्वलां रत्नांगिनीं रत्नशिल्पां रत्नगण्यां रत्नविद्यां रत्नाकरीं सम्यक्दर्शिनीं ज्ञानीं सम्यक्चरितस्मितां रत्नत्रयां रत्नपूर्णां नमस्ते ज्वालामालिनीं ज्वालामालिनीं आदिलक्ष्मीं धनलक्ष्मीं धान्यलक्ष्मीं महाद्युतिं संतानलक्ष्मीं गजलक्ष्मीं वीरलक्ष्मीं महाद्भुतां विद्यालक्ष्मीं जयलक्ष्मीं
अष्टलक्ष्मी स्वरूपिणी वरलक्ष्मीं महालक्ष्मीं नमस्ते ज्वालामालिनी। अहिंसा पूर्णां श्रीपूर्णां जिनभक्तिप्रपूर्णिकां गुणपूर्णां प्रभापूर्णां ज्वलपूर्णां ज्वलेश्वरीं प्रीतिपूर्णां दिव्यपूर्णां धृतिपूर्णां धनेश्वरीं भक्तिपूर्णां ज्ञानपूर्णां नमस्ते नमस्ते ज्वालामालिनीं। अन्नपूर्णां सदापूर्णां मुक्तिपूर्णां जयंकरीं महत्पूर्णां बृहत्पूर्णां धनपूर्णां घनेश्वरीं सत्यपूर्णां नित्यपूर्णां न्यायपूर्णां यशस्करीं क्षमापूर्णां कृपापूर्णं नमस्ते नमस्ते ज्वालामालिनी। शास्त्रपूर्णां परिपूर्णां जयपूर्णां शिवंकरीं धीपूर्णां करुणापूर्णां प्रपूर्णां परमेश्वरीं ज्ञानपूर्णां गुणपूर्णां सर्वपूर्णां शुभंकरीं वरपूर्णां महापूर्णां नमस्ते ज्वालामालिनीं। रत्नपूर्णां धर्मपूर्णां लोकपूर्णां महेश्वरीं शक्तिपूर्णां युक्तिपूर्णां जीवपूर्णां निरन्तरीं भव्यपूर्णां दिव्यपूर्णां बुद्धिपूर्णां जिनेश्वरीं पूर्णां पूर्णपरात्परीं नमस्ते नमस्ते ज्वालामालिनीं। स्वरपूर्णां वर्णपूर्णां नादपूर्णां सुधाकरीं धनपूर्णां धान्यपूर्णां प्रभापूर्णां विभावरीं ध्यानपूर्णां तपःपूर्णां ब्रह्मपूर्णां चिदंबरीं शान्तिपूर्णां सत्त्वपूर्णां नमस्ते ज्वालामालिनी। यंत्रपूर्णं मंत्रपूर्णं तंत्रपूर्णं तपोधरी क्षमापूर्णं
कृपा पूर्णं नीति पूर्णं महोदरीं भक्ति पूर्णं न्याय पूर्णं स्वस्ति पूर्णं गुणेश्वरीं पूर्णमंगल मालां नमस्ते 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 ज्वालामालिनी ओम आम क्रोम हीम मंत्रचित्तां सर्व पाप विमोचिनीं ओम आम क्रोम हीम मंत्रवरियां पर्वतापनिवारिणीं ओम आम क्रोम हीम मंत्रश्रेष्ठां सर्वशत्रुनिबर्हिणीं द्विशतोत्तरनामाढ्यां नमस्ते नमस्ते ज्वालामालिनी ओम आम क्रोम हीम मंत्रयक्षीम सिद्धयक्षीम यक्षोज्वलाम अणिमाम महिमाम चैव गरिमाम लघिमाम तथा प्राप्तिम प्राकाम्यम चैव ईशित्वं वशित्वावृतं सिद्धिश्रीं सिद्धिमालांबां नमस्ते नमस्ते ज्वालामालिनी चक्रस्थिता पृथ्वी तत्त्वस्वरूपिणी स्वाधिष्ठान चक्रस्थिता जलतत्त्वस्वरूपिणी मणिपुरा चक्रस्थिता अग्नितत्त्वस्वरूपिणी अनाहते वायुतत्त्वां नमस्ते ज्वालामालिनी विशुद्धचक्रश्रीसंस्थां आकाशतत्त्वरूपिणी आज्ञाचक्रस्थितां देवीं ज्ञानाग्निस्वरूपिणी सहस्रे सर्वतोमुखी त्वं चक्रां चक्रमालिनी पञ्चेन्द्रियसंस्थिताम्बां नमस्ते ज्वालामालिनी सप्तार्चीं करालीं कालीं मनोजवां सुलोहितां धूम्रवर्णां स्फुलिंगिनीं विश्वरुचिं सप्तज्वलां ओजोरूपां सहोरूपां भ्राजतेजो विराजितां त्वं विश्वास्थां च बलस्थां नमस्ते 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 ज्वालामालिनी आ
चैत्रां चैव वैशाखां ज्येष्ठां आषाढां तथा श्रावणं च भाद्रपदां अश्वयुजां च कार्तिकां मार्गशिरां पुष्यां माघां फाल्गुनीं मासमालिनीं त्वं वसन्तादिऋतुस्थां नमस्ते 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 ज्वालामालिनी पुण्यश्रीजनलब्धाम्बां निष्कामजनलब्धिनीं गुरुभक्तिजनलब्धां जैनज्ञजनलब्धिनीं भक्तिनिष्ठजनलब्धां ज्ञानश्रीजनलब्धिनीं निःस्वार्थजनसंलब्धां नमस्ते ज्वालामालिनी गवकेसरि स्नेहाख्यां मित्रभावप्रघर्षिणीं समन्तमार्गदर्श्यां शान्तावरणमोहिनीं निरुवैरपुण्यभूमिस्थां अहिंसा भौम श्रीनिधिं सिंहनाम शाश्वतां नमस्ते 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 ज्वालामालिनी अहिंसाराज्यसाम्राज्ञीं अहिंसागुणसागरीं अहिंसागुणसम्प्रीताम् अहिंसातत्त्वमालिनीं अहिंसारत्नश्रीमालाम् अहिंसागुणभूषिणीं अहिंसाव्रतसन्दीप्तां नमस्ते नमस्ते ज्वालामालिनीं अहिंसाजनश्रीमोदां अहिंसागुणशेखरीं अहिंसागुणश्रीकीर्तिम् अहिंसागुणश्रीनिधिम् अहिंसा सिन्धुश्रीमुक्ता अहिंसा भावपल्लवीम् अहिंसा गुणश्रीशीलां नमस्ते ज्वालामालिनी अहिंसा धर्मश्रीवत्सां अहिंसा तत्त्वदीपिकां अहिंसा गुणसंपन्नां अहिंसा जनवर्धिनीं अहिंसा मेरुनिलयां अहिंसा गुणशालिनीं अहिंसा तत्त्वसाकारं नमस्ते नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं मन्त्रतत्त्वम् आशाबीज निपातिनी आशाबीज निपातिनी
ओम आम क्रोम हीम मंत्रमुखीम आरोग्य भाग्य वर्धिनीम ओम आम क्रोम हीम मंत्रनेत्राम रत्नत्रय प्रभासिनीम त्रिशतोत्तर नामाढ्याम नमस्ते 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 ज्वालामालिनी ॐ आं क्रों ह्रीं अर्हयक्षीं अर्हद्बिम्बाङ्कशेखरीं अनुपमाम् अनुश्रेयम् अर्हन्तपदभृङ्गिनीम् अप्रमेयाम् अनुग्रहाम् अमूल्याम् अमरेश्वरीम् अघातिघाति कर्मज्ञाम् नमस्ते ज्वालामालिनी अनेकांताम् अगणिताम् अपूर्वाम् अतिविस्तराम् अभीष्टदाम् अकुंठिताम् अजयाम् अनुशासिनीम् अर्चिताम् अचलाम् अग्राम् अर्थाम् अक्षमालिनीम् अनुश्रेयाम् अचञ्चलाम् नमस्ते ज्वालामालिनी अद्वितीयाम् अधिकृताम् अविनाशीम् अनन्तिकाम् अभीष्टाम् अमृताम् अक्षाम् अग्निश्रीम् अग्निमालिनीम् अदृष्टाम् अंकिताम् अर्हाम् अमोघाम् अंकमालिनीम् अनन्याम् अवलोकिताम् नमस्ते ज्वालामालिनीम् अन्नकष्टनिवाराम्बाम् अन्नदानप्रहर्षिणीम् अन्नाम् अन्नदाम् अन्नादम् अन्नछत्रनिवासिनीम् अन्नदात्रीम् अन्नविद्याम् अन्नचेतनकारिणीम् अन्नप्रियाम् अन्नमुखीम् नमस्ते नमस्ते ज्वालामालिनीम् आराधिताम् आत्मसाक्षीम् आशाधरपुरस्कृताम् आयोजिनीम् आत्ममित्राम् आप्ताम् आनन्दमालिनीम् आनन्दिताम् आर्याम् आस्थाम् आवृताम् आत्मगोचराम् आश्रितानन्दनिलयम् नमस्ते ज्वालामालिनीम् इलाम् ईश्वरीम् उच्छाम् उपवीतन्तरार्थिनीम् उडिप्रियाम् ऊहातीताम् ऋतुश्रीम् ऋतुमालिनीम् येलाप्रियाम् ऐश्वर्यस्थाम् ओजावतीम्
ओंकारिणीं अहंकार विनाशाम्बां नमस्ते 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 ज्वालामालिनीं कंकालीं कालकालेशीं कालिकां कालिकाम्बिकां शांतकालीं रुद्रकालीं भद्रकालीं भयंकरीं घोरकालीं वर्णकालीं जयकालीं रणोज्वलां चंडकालीं शिवकालीं नमस्ते ज्वालामालिनी। ओम आम क्रोम हीम ओम आम क्रोम ह्रीम मंत्रचित्तां त्यागबुद्धिप्रचोदिनीं ओम आम क्रोम ह्रीम मंत्रपूतां दानबुद्धिप्रकाशिनीं ओम आम क्रोम ह्रीम मंत्र दिव्यां धनधान्य विवर्धिनीं चतुर्शतोत्तरनामाढ्यां नमस्ते नमस्ते ज्वालामालिनीं। ओम आम क्रोम ह्रीम कर्मयक्षीं कल्पद्रुमां रूपाकरीं कामदुघां कीर्तिमतीं कीर्तिश्रीं कीर्तिमालिनीं कर्णाशा परिपूराम्बां अरिवस्त्रप्रदायिनीं कर्णकुंती दर्शनाख्यां नमस्ते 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 ज्वालामालिनीं। कुंकुमांक पूजा प्रियां कांतिं कुसुममालिनीं कर्म सिद्धांत संपन्नां कर्मज्ञां कर्मकौशलां संवरस्थां निर्जरस्थां कर्मश्रीं कर्ममालिनीं कर्मयुक्तां कर्मलोलां नमस्ते नमस्ते ज्वालामालिनीं खेचरीं खचरज्योतिं खंडितां खड्गमालिनीं ख्यातरूपां ख्यातिमान्यां खचितां खनिमालिनीं खगप्रियां खगपूज्यां ख्यातां खगमालिनीं खद्योतिनीं प्रख्यातिनीं नमस्ते ज्वालामालिनीं गुरुहर्षां गुरुचित्तां गण्यां गंधर्वमालिनीं गुरुकीर्तिं गुरुकीर्तिं गुरुपूज्यां गुणाम्बां गहनां गुणीं गुणवंतीं गुणेश्वरीं गुणमतीं गुरुप्रियां गुणाश्रितां गुणातीतां
नमस्ते ज्वालामालिनी। गुणोज्ज्वलं गुणाम्बिकां गुणस्थां गुणमालिनीं गहनां गुणसंकेतां गुरुमण्डलमालिनीं गोष्ठिप्रियां गोष्ठिवन्द्यां गन्धश्रीं गन्धमालिनीं गुणजैन जनप्रीतां नमस्ते नमस्ते ज्वालामालिनी। गवारूपां गवाप्रियां गोमतीं त्वं गोपालिनीं गायत्रीं गगनां गम्यां ग्रहश्रीं ग्रहमालिनीं गृहाम्बां गृहसंवर्धां गुरुद्रोहि विमर्दिनीं गन्धप्रियां सुगन्धिनीं नमस्ते नमस्ते ज्वालामालिनीं। गानप्रियां गेयस्तुतां ग्रहितां गगनमालिनीं गुणशीलां गुणवेद्यां गुरु आशीर्वादमालिकां गुणवरियां गुणाग्रणीं गीतश्रीं गीतमालिनीं गुणितां गुणसंस्तुतां नमस्ते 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 ज्वालामालिनी। ॐ आं क्रों ह्रीं मन्त्रगण्यां सर्वाभीष्टप्रदायिनी। ॐ आं क्रों ह्रीं मन्त्रमान्यां सर्वकल्याणदायिनीं ॐ आं क्रों ह्रीं मन्त्रख्यातां सर्वकष्टनिवारिणीं पञ्चशतोत्तरनामाढ्यां नमस्ते नमस्ते ज्वालामालिनीं। ॐ आं क्रों ह्रीं घनयक्षीं घनश्रीं घनमालिनीं घनाम्बिकां घनतेजां घातबुद्धिविनाशिनीं घोरिणीं घोरसंहारीं घटानुघटिमर्दिनीं ज्ञकारवर्णश्रेयाम्बां नमस्ते ज्वालामालिनीं। चरुप्रियां चित्तप्रभां चित्रश्रीं चित्रमालिनीं चतुर्दशी घनविज्ञां चूडां चैत्यालयप्रियां चिरन्तनां चेतनाम्बां चिन्मयीं चिरबिम्बिनीं चित्कलां चारुवदनां नमस्ते नमस्ते ज्वालामालिनी। चिच्छक्तिं चेतनारूपां चिद्रूपां
चिरकीर्तिनीं चित्कलां चित्प्रभां चित्तां चिन्तां चरितमालिनीं चारुमतीं चारुलेखां चन्द्रप्रभपदाश्रितां चलशत्रुविनाशां वां नमस्ते नमस्ते ज्वालामालिनी जैनकार्यसमुद्भूतां जैनहोमविभावरीं जैनशासनसंपन्नां जैनश्रीबोधमालिनीं जैनसङ्कुलचिन्मात्रां जैनसङ्कुलवर्धिनीं जैनसङ्कुलश्रीमुद्रां नमस्ते नमस्ते ज्वालामालिनीं जैनाकाशप्रकाशाम्बां जैनसागरचन्द्रिकां जैनागम समाराध्यां जैनश्री शास्त्रमालिनीं जैनश्रावकी श्रीपुष्पां जैनश्रीकाव्यमालिनीं जैनाचारविधिलास्यां नमस्ते नमस्ते ज्वालामालिनीं जैनसङ्कुलश्रीदेवीं जैनसङ्कुलसिन्धुरां जैनसङ्कुलश्रीशक्तिं जैनसाम्राज्यशालिनीं जैनागमसमाराध्यं जैनाब्धिनिधिमालिनीं जैनश्रीतत्त्वधर्माम्बां नमस्ते ज्वालामालिनीं जैनसद्गुणवर्षाम्बां जैननीतिप्रियान्वितां जैनतत्त्वविवर्धाम्बां जैनतत्त्वगुणोज्ज्वलां जिनेश्वरीं जिनमान्यां जिनपूज्यां जयाम्बिकां जिनवेद्यां जिनराज्ञीं नमस्ते नमस्ते ज्वालामालिनीं जैनयक्षिणीश्रीप्रख्यां जैनतत्त्वसमन्वितां जैनाकाशविहाराम्बां जैनश्रीखनिविद्रुमां जैनश्रीकुलश्रीरक्षां जैनतत्त्वनिभाननीं जैनश्रीतत्त्व श्रीपूर्णां नमस्ते नमस्ते ज्वालामालिनीं
जैननीति प्रपालम्बाम् जैनसंकुलचित्प्रभाम् जैनश्रीतत्वधामाम्बाम् जैन मंदारमालिनीम् जैन श्रीसंघतोषाम्बाम् जैन तत्वकिरीटिनीम् जैन होम विभवाम्बाम् नमस्ते नमस्ते ज्वालामालिनीम् जिनप्रियां जिनोज्ज्वलां जिनयक्ष्मीं जिनेश्वरीं जिनमान्यं जिनवश्यां जिनांगनां जिनप्रभां जिनचित्तां जिनभाग्यां ज्वालराज्ञी वराम्बिकां जिनकीर्तिं जिनाग्रणीं नमस्ते ज्वालामालिनीं जिनमणिं जिनरत्नां जिनश्रीं जिनकौस्तुभां जर्झरीजनपोषाम्बां जपश्रीं जपमालिनीं जरारूरां जगज्ज्योतिं ज्योतिश्रीं ज्योतिमालिनीं जैनजगत्प्रपालाम्बां नमस्ते नमस्ते ज्वालामालिनी ॐ आं क्रों ह्रीं मंत्रद्रुमां जिनभक्तिप्रदायिनीं ॐ आं क्रों ह्रीं मंत्रख्यातां जिनाचारविवर्धिनीं मंत्रद्रुमां जिनभक्तिप्रदायिनीं ॐ आं क्रों ह्रीं मंत्रख्यातां जिनाचारविवर्धिनीं ॐ आं क्रों ह्रीं मंत्रमात्रां शुद्धज्ञानप्रदायिनीं षट्शतोत्तरनामाढ्यां नमस्ते नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं जययक्षीं जयस्थां जयमालिनीं जयस्थितां जयस्मितां जगतीं जगमालिनीं जपयज्ञप्रियां चेतां जयश्रीं जिनमालिनीं जैनयज्ञप्रियां ज्येष्ठा
नमस्ते ज्वालामालिनी। जप वेद्याम जप प्रीताम जीवश्रीम जीवमालिनी जयकारिणीम जरानिधिम ज्ञानाम्बाम ज्ञानदायिनीम ज्ञानस्मिताम ज्ञानस्थिताम ज्ञानेशीम ज्ञानप्रज्वलाम ज्ञानिनीम ज्ञानपूर्णाम्बाम नमस्ते नमस्ते ज्वालामालिनी। ज्ञानगण्यां ज्ञानवंद्यां ज्ञानाग्निं ज्ञानमालिनीं ज्ञानवर्षं ज्ञानहर्षां टकारवर्गलासिनीं ठकारगेयवासाम्बां डमरीनादमोदिनीं ढक्कानाद नर्तनाम्बां नमस्ते ज्वालामालिनीं। नकारमन्त्रश्रीदेवीं नकारमन्त्रश्रीप्रभां नकारजपसुप्रीतां नकारसिन्धुचन्द्रिकां नकारशक्तिसंविज्ञां नकारमन्त्रमाधुरीं नकारमन्त्रनिलयां नमस्ते नमस्ते ज्वालामालिनीं। नकारमन्त्रश्रीदिव्यां नकारतत्त्वभासुरीं नकारसारसर्वस्वां नकारपदमालिनीं नकारवर्णश्रीमात्रां नकारतत्त्वमालिनीं नकारज्ञानसन्दात्री नमस्ते नमस्ते ज्वालामालिनी। नकारमन्त्रसम्पन्नां नकारज्ञानसिन्धुरां नकारऋणकिरणश्रीं नकारमन्त्रमालिनीं नकारोज्ज्वलभौमश्रीं नकारमुद्रमालिनीं नकारश्रीप्रभापूर्णां नमस्ते नमस्ते ज्वालामालिनीं। त्रिशूलिनीं त्रिनेत्रिणीं तन्त्रज्ञां तन्त्ररूपिणीं तपस्विनीं तपोवेद्यां तेजश्रीं तैजसात्मिकां तृप्तिदातां सदा तृप्तां त्यागिनीं त्यागमालिनीं तत्परां त्राणदाताम्बां नमस्ते ज्वालामालिनीं।
ज्वालामालिनी त्रिकालज्ञां तपोवेद्यां त्रिस्तां त्रिपुरमालिनीं तर्किणीं तारिणीं तथ्यां तीर्थंकरपदमालिनीं तीर्थश्रीं तीर्थमालाम्बां तारामण्डलमालिनीं तैलिमूलां तैलेश्वरीं नमस्ते नमस्ते ज्वालामालिनी दीक्षितां दुर्लभां दिव्यां दयासंपन्नमालिनीं दवानलां दोषहंत्री दिव्यश्रीं दिव्यमालिनीं दियां दक्षां दयां दीप्तां दीपश्रीं दीपमालिनीं दारिद्र्यबीजदहनी नमस्ते नमस्ते ज्वालामालिनी धृतीं धात्रीं ध्रुवां धीरां धीमहीं धैर्यवर्धिनीं धारिणीं धरणीं धन्यां धर्मश्रीं धर्ममालिनीं धर्मप्रियां धर्ममूर्तीं धैर्यस्थां धनुर्धारिणीं धनश्रीं धनदाताम्बां नमस्ते नमस्ते ज्वालामालिनी ॐ आं क्रों ह्रीं मंत्रभाग्यां सत्संतानवर्धिनी ॐ आं क्रों ह्रीं मंत्रलोकां शुभलाभप्रदायिनी ॐ आं क्रों ह्रीं मंत्रतीर्थां निस्वार्थगुणवर्धिनी सप्तशतोत्तरनामाढ्या नमस्ते नमस्ते ज्वालामालिनी ॐ आं क्रों ह्रीं मंत्रयक्षीं नव्यां नक्षत्रमालिनीं नियामकीं नियोजिनीं नित्यश्रीं नित्यमालिनीं नित्यशुद्धां नित्यबुद्धां नानानरकनाशिनीं नीतिज्ञां नियमप्रीतां नमस्ते ज्वालामालिनी निर्लिप्तां निष्ठुरां नित्यां नन्दिनीं नागवन्दितां निवेदितां निहारिकां नीलाद्रिप्रकारावृतां निष्कलंकां नित्यपुण्यां निर्धरीं नीतिमालिनीं निष्कर्षिणीं निमिषाम्बां नमस्ते नमस्ते ज्वालामालिनी
पवित्रां पावनीं पात्रां प्रतीक्षां परिवर्तिनीं पुनीतां प्रतिमां प्राप्तिं प्रभामण्डलमालिनीं प्रफुल्लां प्रतीकां पुण्यां प्रतिष्ठसारमोदिनीं प्रसिद्धां प्रसिद्धां परमसत्यां नमस्ते नमस्ते ज्वालामालिनीं। प्रबुद्धां प्रशंसां प्राज्ञां परां प्रकृतिं मालिनीं प्रेरणां प्रतिभां प्राज्ञां पुराढ्यां प्रसन्नात्मिका पुण्योज्ज्वलां पाशहस्तां प्रणम्यां प्रभामालिनीं प्रमोदिनीं प्रसादिनीं नमस्ते नमस्ते ज्वालामालिनीं। पुण्यकलां पुण्यनिधिं पुण्याक्षीं पुण्यपल्लवां पुलकितां परात्परां पुण्यश्रवणकीर्तनां प्रतिष्ठितां पुण्यतेजां प्रणवां प्रणावमालिनीं पूर्णश्रीं पुण्यमालाम्बां नमस्ते ज्वालामालिनीं। फलप्रदां फलाधिक्यां फलसौभिक्षदायिनीं फलप्रियां फलप्रीतां सुफलां फलमालिनीं फलश्रीं फलभूमेशीं फलमादलसुप्रियां फलाम्बिकां फलात्मिकां नमस्ते नमस्ते ज्वालामालिनीं। बलस्थां बसदिप्रियां बालग्रहनिवारिणीं ब्रह्मरूपां बृहन्मायां ब्राह्मीं ब्रह्माण्डमालिनीं बकुळां बहुरूपाम्बां बलाढ्यां बडवानलां बृहतीं बन्धुरालयां नमस्ते ज्वालामालिनीं। ॐ आं क्रों ह्रीं मन्त्रमालां गृहभाग्यविवर्धिनीं ॐ आं क्रों ह्रीं मन्त्रसूत्रां धनधान्यविवर्धिनीं ॐ आं क्रों ह्रीं मन्त्रोज्ज्वलां गृहसौभिक्षदायिनीं अष्टशतोत्तरनामाढ्यां नमस्ते ज्वालामालिनीं। ॐ आं क्रों ह्रीं भौमयक्षीं भाग्यश्रीं भाग्यमालिनीं भारतीं भ्रमरां भर्गां भैरवीं भगमालिनीं भगवतीं भवहन्त्रीं भटारश्रीवर्धिनीं भटारवाणी वैखरीं नमस्ते
ज्वालामालिनी भामिनीं भावितां भव्यां भूतप्रेतभयापहां भवचक्रनिवारां भक्तिश्रीं भक्तिमालिनीं भारवीं भक्तवत्सलां भटारजनमालिनीं भासुरीं भक्तिश्रीयक्षीं नमस्ते ज्वालामालिनीं। महिमां मुक्तिदां मायां मर्मज्ञां मत्स्यभाणिनीं मर्षिणीं मन्थिनीं मान्यां मन्त्रश्रीं मन्त्रमालिनीं मनीषां मोहिनीं मित्रां ममतां मित्रमालिनीं लोकमङ्गलमालाम्बां नमस्ते ज्वालामालिनी। मञ्जुळां मान्यतां मुख्यां महामहिषवाहिनीं महासिद्धिं महाबुद्धिं मान्यश्रीं मणिमालिनीं मधुमतीं महामायां मेघनां मेघमालिनीं महोन्नतां महाबलां नमस्ते ज्वालामालिनीं। यशस्यरीं यशोधरां युगश्रीं युगमालिनीं यशस्विनीं यशोभूषां यशाङ्गीं यशमालिनीं योगिनीं योगदां योग्यां योगश्रीं योगमालिनीं यन्त्रश्रीं यन्त्रमालाम्बां नमस्ते ज्वालामालिनीं। राकेशीं रक्षितां रूपां राखीबन्धनबान्धवीं राजश्रीं राजसंपूज्यां रत्नश्रीत्रयमालिनीं रागिणीं रञ्जितां रम्यां रैतश्रीं रैतहर्षिणीं रसज्ञां रजनीं रुद्रां नमस्ते ज्वालामालिनीं। ललितां लक्षितां लक्ष्मीं लावणीं लावण्यशालिनीं लोकतेजां लोकमातां लीलाश्रीं लोकमालिनीं लोकचित्तं लोकपूर्णं लताश्रीं लतामालिनीं लोकप्रियां लोकेश्वरीं नमस्ते ज्वालामालिनीं। ॐ आं क्रों ह्रीं
मन्त्रामृतां निर्मलत्वप्रदायिनीं ॐ आं क्रों ह्रीं मन्त्रभव्यां नित्यकल्याणदायिनीं ॐ आं क्रों ह्रीं मन्त्रतेजां नित्यतृप्तिप्रदायिनीं नवशतोत्तरनामाढ्यां नमस्ते नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं वरयक्षीं वञ्चनाजनखण्डिनी वज्रपञ्जरमध्यस्थां विषज्वालनिबर्हिणीं विद्यां विश्वामालाम्बां वनज्वालनियन्त्रिणीं वासन्तिकां विशेषस्थां नमस्ते नमस्ते ज्वालामालिनीं विनीतां वत्सलां वक्तां वनश्रीं वनमालिनीं विश्वेशीं वरदहस्तां वैभवीं विश्वमालिनीं शान्तिवर्मभक्तिप्रीतां सुतभाग्यप्रदायिनीं श्रीवर्मजिनदिव्यज्ञां नमस्ते ज्वालामालिनीं श्रीकरीं श्रीधरीं श्वेतां श्यामयक्षकुटुम्बिनीं त्वं श्रावकीहं सप्रभां श्रावकी सङ्घमालिनीं श्वेतवस्त्रजनप्रीतां श्रावकी जनमालिनीं श्रावकाचारसन्तुष्टां नमस्ते नमस्ते ज्वालामालिनीं श्रावणीं श्रुतपञ्चमीं श्रावकी जनचन्द्रिकां श्रावकी जनमध्यस्थां श्रेयश्रीं श्रेयमालिनीं श्रावकश्रावकीमित्रां शुक्रभानुदिनप्रियां श्रीकृष्णशुक्लपक्षस्थां नमस्ते नमस्ते ज्वालामालिनीं षोडशभावदीप्ताम्बां सत्यां सत्यमालिनीं सुरभिं सान्त्वनीं सभ्यां स्वर्णवस्त्रोपशोभितां सावित्रीं सञ्जनां श्रोतां सस्यश्रीं सस्यमालिनीं त्रिसन्ध्याकालमालाम्बां नमस्ते नमस्ते ज्वालामालिनीं स्वस्तिश्रीं स्वस्तिनिलयां स्वस्तिकां स्वस्तिमालिनीं स्थितप्रज्ञां
समचित्तां सुशीलां स्वर्णमालिनीं सौदामिनीं सुहर्षिणीं सनातनीं सुमंगलीं सत्यश्री भक्ति सहस्रीं नमस्ते ज्वालामालिनीं समुन्नतां समन्वितां शिवश्रीं शिवमालिनीं सच्चरित्रां समुज्ज्वलां श्री जैन संस्कृति प्रियां सभाप्रियां स्यमन्तिकां सव्यश्रीं सव्यमालिनीं सत्कारिणीं सदाशयां नमस्ते ज्वालामालिनीं सहनां सवितां सभ्यां सर्वमंगलदायिनीं सरितां साधिकां सौम्यां सर्वमंगलवर्धिनीं सारिकां सुमनां सक्तां सर्वमंगलकारिणीं सन्निधिं सन्मतिं स्तुत्यां नमस्ते ज्वालामालिनीं हितैषीं हितकारिणीं हितशत्रुत्वक्रोधिनीं हर्षिणीं हर्षमालाम्बां क्षेमश्रीं क्षेममालिनीं क्षेत्रमण्डलमध्यस्थां क्षेत्रक्षेत्रज्ञपालिनीं क्षेत्रपालेश्वरीं देवीं नमस्ते नमस्ते ज्वालामालिनीं सर्वकष्टनिवाराम्बां सर्वक्लेशनिवारिणीं सर्वमंगलसन्दात्रीं सर्वलोकसुखाशिता मांगल्यभाग्यवृद्धिश्रीं इष्टाभीष्टप्रदायिनीं सर्वश्रीमातृरूपश्रीं नमस्ते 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 ज्वालामालिनीं ओंकारबीजमंत्रस्थां सर्वलोकान्तरस्थितां ओंकारबीजमंत्रस्थां आत्मदर्शनकारिणीं क्रोंकारबीजमंत्रस्थां कामितार्थप्रदायिनीं ह्रींकारस्थां मोक्षदात्रीं नमस्ते नमस्ते ज्वालामालिनीं सहस्रनामबिम्बश्रीं नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं नित्यमन्त्रां नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं मन्त्रमित्रां नमस्ते ज्वालामालिनीं नमस्ते नमस्ते मातः नमस्ते ज्वालामालिनीं ॐ आं क्रों ह्रीं श्री
ज्वालामालिनी देवी सहस्रनामावलियुक्त शतक संपूर्णम्। ज्वालिनी प्रसादेन शांतिरस्तु तुष्टिरस्तु पुष्टिरस्तु सिद्धिरस्तु श्रीरस्तु सौभाग्यमस्तु स्वस्तिरस्तु शुभमस्तु सौभाग्यम अभिवृद्धिरस्तु। ओम आम क्रोम ह्रीम मंत्र दिव्यां नमस्ते ज्वालामालिनी मंगलं स्वस्तिश्रीं समस्त सन्मंगलानि भवन्तु। मंगलं स्वस्तिश्रीं जिनधर्मचिरजीयात्। मंगलं स्वस्तिश्रीं सर्वे जनाः सुखिनो भवन्तु। ओम आम क्रोम ह्रीम मंगलश्रीं नमस्ते ज्वालामालिनी। ज्वालामालिनी स्तोत्रम् इदं परमानन्ददायकम् एककाले पठेन्नित्यं सर्वसौभाग्यवर्धनम् यशार्थि यशमाप्नोति सुखार्थि चाप्नुयात्मुखम् ज्ञानार्थी ज्ञानमाप्नोति यशोर्थिः चाप्नुयाद्यशः। व्यवहारे च जयदं शत्रुबाधानिवारणं शुभदं सर्वकार्येषु इष्टकाम्याकरो वशः। वाक्पटुत्व यशोरूप धैर्य आरोग्यादि संपदं लभन्ते क्षणमात्रेण ज्वालामालिनी प्रसादतः। सहस्रनामार्चनानन्तरे षोडशोपचार पूजां समर्पयामि। जैनमदं जैनमिदं जैनात् चैनमुदच्यते। जैनस्य जैनमादाय जैनमेवावतिष्ठते। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ ॐ ॐ शान्तिः शान्तिः शान्तिः। ॐ स्वस्तिः स्वस्तिः स्वस्तिः।